श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं लब्धपापमनोदूरायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायम्। ओं नमः चण्डिकायै। ब्रह्मोवाच विमानं तन्मनोवेगं यत्र स्थानान्तरे गतं न जलं तत्र पश्यामो विस्मिता स्मो वयं तदा वृक्षा सर्वफलारम्या कोकिलारावमण्डिताः महीधरा कामं वनानि उपवनानि च नार्यश्च पुरुषश्चैव पशवश्च सरिध्वराः वाप्यकूपास्तटाकाश्च फल्वलानि च निर्जराः पुरतो नगरं रम्यं दिव्यप्राकारमण्डितं यज्ञशाला समायुक्तं नानाहर्म्यविराजितम्। प्रत्यप्यज्ञातदा जाता अस्माकं प्रेक्ष्य तत्पुरं स्वर्गोऽयमिति केनासौ निर्मितोऽस्ति तदद्भुतं राजानं देवसङ्काशं व्रजन्तं मृगयां वने अस्माभिः संस्थिता दृष्टा विमानोपरि चाम्बिका क्षणाचालगगने विमानं पवनेरितं मुहूर्ताद्वा ततः प्राप्तं देशे चान्ये मनोहरे नन्दनं च वनं तत्र दृष्टमस्माभिरुत्तमं पारिजाततरुच्छाया संश्रिता सुरभिस्थिता चतुर्धन्तो गजस्तस्याः समीपे समवस्थितः अप्सरसां तत्र वृन्दानि मेनका प्रभृतीन च क्रीडन्ति विविधैर्भावैः गाननृत्यसमन्वितैः मन्दारवाटिका मध्ये गायन्ति च रमन्ति च दृष्टशतक्रतुस्तत्र पौलोम्यासहितप्रभुः वयं तु विस्मिताश्चास्म दृष्ट्वा त्रैविट्टपं तदा यातपतिं कुबेरं च यमं सूर्यं विभावसुं विलोक्य विस्मिताश्चास्म वयं तत्र सुरान् स्थितान् तदा विनिर्गतो राजा पुरा तस्मात् सुमण्डितात् देवराजैवाक्षोभ्य नरवाह्यावनौ स्थितः तथा वयं तच्च चचालतरसा गतं ब्रह्मलोकं तदा दिव्यं सर्वदेव नमस्कृतं तत्र ब्रह्माण्ड मामो चतुश्चतुर्वक्त्र कोऽयं ब्रह्मा सनातनः ताववोचमहं नैव जाने सृष्टिपतिं पतिं कोऽहं कोऽयं किमर्थं वा प्रमोयं मम चेश्वरौ क्षणादत विमानं तच्च शालासु मनोजवं कैलासशिखरे प्राप्तं रम्ये यक्षगणान्विते मन्दारवाटिका रम्ये कीरकोकिलकूजिते वीणामुरजवाद्यश्च नादिते सुखदे शिवे यथा प्राप्तं विमानं तत्तदैव सदनाच्छुभात् निर्गतो भगवान् शम्भुः वृषारूढत्रिलोचनः पञ्चाननो दशभुजः कृतसोमार्धशेखरः व्याघ्रचर् शिवेन सह पुत्रौ द्वौ व्रजमाणौ विरेजतुः नन्दिप्रभूतयः सर्वे गणपाश्च वराचते जयशब्दं प्रयुञ्जाना व्रजन्ति शिवपृष्ठगाः तं वीक्ष्य शङ्करं चान्यं विस्मितास्तत्र नारद मातृभिः संशयाविष्टः तत्राहं न्यवसं मुने क्षणात् तस्मात् गिरिशृङ्गात् विमानं वातरं सहसा वैकुण्ठसदनं प्राप्तं रमा रमणमन्दिरम् असम्भाव्य विभूतिश्च तत्र दृष्टा मया सुत विसिंश्ये तदा विष्णुः दृष्ट्वा तत्पुरमुत्तमं सदनाग्रे ययौ तावद्धरी कमललोचनः हतसि कुसुमाभासः
विज्यमानस्तदा लक्ष्म्या कामिन्या चामरे शुभैः तं वीक्ष्य विस्मिता सर्वे वयं विष्णुं सनातनं परस्परं निरीक्षन्तः स्थिता तस्मिन् वरासने ततश्चचालतरसा विमानं वादरं हसा सुधा समुद्रसम्प्राप्तो मिष्टवरी महोमिमान् यादो गणसमाकीर्णः चलद्वीचि विराजितः मन्दारपारिजाताद्यैः पादभैरते शोभितः नानास्तरणसंयुक्तो नानाचित्रविचित्रतः मुक्ताधाम परिक्लिष्टो नानाधाम विराजितः अशोकपकुलाश्चैश्च वृक्षैः कुरुपकादिभिः संवृतः सर्वतः सौम्यैः केतकी चम्पक द्विरेपातिरणत्कारैः रञ्जितः परमाद्भुतः तस्मिन् द्वीपे शिवाकारः पर्यङ्कः सुमनोहरः रत्नालिखचितोद्यर्थं नानारत्नविराजितः दृष्टोऽस्माभिर्विमानस्थैः धूरतः परिमण्डितः नानातरणसंसन्न इन्द्रचापसमन्वितः पर्यङ्कप्रवरे तस्मिन्नुपविष्टावराङ्गना रक्तमाल्यां परधरा रक्तगन्धानुलेपना सुरक्तनयना कान्ता विद्युत्कोटिसमप्रभा सुचारुवदना रक्तदन्तच्छत विराजिता रामा कोट्यधिका कान्त्या सूर्यबिम्बनिभाखिला वरपाशाङ्कुशाभीष्टधरा श्रीभुवने ह्रीङ्कारजपनिष्ठैस्तु पक्षिवृन्दै निषेविता अरुणा करुणामूर्तिः कुमारी नवयौवना सर्वशृङ्गारवेषाढ्या मन्दस्मितमुखाम्बुजा उत्त्यद्भीनकुचद्वन्द्वनिर्जितां भोजकुट्मला नानामणिगणाकीर्णभूषणैरुपशोभिता कनकाङ्गदकेयूरकिरीटपरिशोभिता कनकश्रीतकृत कृताडङ्ग विटङ्गवदनाम्बुजा हृल्लेखभुवनेशीति नाम जापपरायणैः सखीवृन्दैः स्तुता नित्यं भुवनेश्वरी महेश्वरी हृल्लेखाद्याभिरमर कन्याभिः परिवेष्टिता अनङ्गकुसुमाद्याभिः दिवि दृष्ट्वा तां विस्मिता सर्वे वयं तत्र स्थिता भवन् केयं कान्ता च किं नाम न जानीमोऽत्र संस्थितः सहस्रनयना रामा सहस्रकरसंयुधा सहस्रवदना रम्या भाति दूरादसंशयं नाप्सरा नापि गन्धर्वी नेयं देवाङ्गना किल इति संशयमापन्नाः तत्र नारदसंस्थिताः तथासौ भगवान् विष्णुः दृष्ट्वा तां चारुहासिनीं वाचाम्बां स्वविज्ञानात् कृत्वा मनसि निश्चयम् एषा भगवती देवी सर्वेषां कारणं हिनः महाविद्या महामाया पूर्णा प्रकृतिरव्यया दुर्ज्ञेया दुराराध्याल्पभाग्यैश्च देवी विश्वेश्वरी शिवा वेदगर्भा विशालाक्षी सर्वेषामादिरीश्वरी एषा संहृत्य सकलं विश्वं क्रीडति संक्षये लिङ्गानि सर्वजीवानां स्वशरीरे निवेश्य सर्वबीजमयी एषा राजते साम्प्रतं सुरौ विभूतय स्थिता पार्श्वं पश्यतां कोटिशक्रमात् दिव्याभरणभूषाढ्या दिव्यगन्धानुलेपनाः परिचर्या परा सर्वा पश्यतां ब्रह्मशङ्करौ धन्या वयं महाभागाः कृतकृत्या स्म साम्प्रतं यतत्र दर्शनं प्राप्तं भगवत्या स्वयं द्विदं पश्यन्ति पुण्यपूज्याये वदान्यास्तपस्विनः रागिणो नैव पश्यन्ति देवीं भगवतीं शिवां मूलप्रकृतिरेवैषा सदा पुरुषसङ्गता ब्रह्माण्डं दर्शयत् एषा कृत्वा वै परमात्मने द्रष्टासौ दृश्यमखिलं ब्रह्माण्डं देवतासुरौ तस्यैषा कारणं सर्वा माया सर्वेश्वरी शिवा क्वाहं वा क्व सुरा सर्वे रम्भाद्यासुरयोषितः लक्षांशे
न तुलामस्य न भवाम कथञ्चन सैषा वराङ्गना नाम वै दृष्टाया महार्णवे बालभावे महादेवी दोलयन्तीव मां मुदा शयानं वटपत्रे च पर्यङ्के सुस्थिरे दृढे पादाङ्गुष्ठं करे कृत्वा निवेश्य मुखपङ्कजे हेलेलिहन्तं च क्रीडन्त मनैकैर्बालचेष्टितैः रममाणं कोमलाङ्गं वटपत्रपुटे स्थितं गायन्ती दोलयन्ती च बालभावान् मयि स्थिते सेयं सुनिश्चितं ज्ञातं मे दर्शनातिव कामं नो जननी सैषा शृणु त्वं प्रवदाम्यहम् अनुभूतं मया पूर्वं प्रत्यभिज्ञासमुत्थिता इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसहस्रयां संहितायां तृतीयस्कन्धे विमानस्थैर्हरादिभिर्देवी दर्शनं नाम तृतीयोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।